दशगम 9 नवमी दशगे कृष्णा चरितं परमाद्भुतं कल्कीवृतं भविष्यच्च पावनं प्रतिपाद्यते एवं गोशे विराज त्यैभवदि जगन् नेत्रपीयूषमूर्तौ दुष्टा काचिन्निशाचर्यदसमदिगदा चारुयोषित् स्वरूपा स्तन्यं दातुं कुजाग्रं तव मुगजलदे देवचिक्षेपयावद् तावक्षीरं सजीवं कपटशिशुरहो पीतवां स्वं क्षणेन भूयशौरे व्रजे वै शकडदनुसुद प्राप्तवान् संहृतोऽयं वादात्मा दानवश्च प्रविततदरणी भारनाशेन कृतः दृष्ट्वैवं ते महत्त्वं धनुजहृदि चणं तादृशीं बाललीलां त्वन्मायामोहितत्वाद् बदपशुपा विस्मयं मोदमापन् नन्द पश्यन् कदाचित् निज निलयगतं यादवाचार्यवर्यं गर्गं ते कारयामास च विधिवदसौ नाम कृष्णेति तेन रामाख्यां सोदरे ते मुनिरदकलयन् वैभवं च त्वदीयं नन्दादिभ्यः प्रशंसन् निजपदमिहसं प्राप्तवान् भक्तवर्यः दृष्टं मात्रा समस्तं जगदिह वदने मृत्तिका भक्षणं ते व्याकुर्व्यन्त्या शिशूनाम् अथ वजनवशात् किन्वितो हन्तचित्रं भूयस्तूर्णं भवान् मङ्गलगुणगदवान् देववृन्दावनं तत् युष्मद्गात्रोरुशोभां प्रतुलितयमुना तीरसंस्तं मनोज्ञम् वन्याशं त्वय्यदीशे कलयति तरसा श्रीधराहो विरिञ्जो गोपान् वत्सान् त्वदीयान् अहरदयि विभो तावदेव स्वरूपं संख्याहीनं परं त्वाम् अपि कवलधरं वीक्ष सम्भ्रान्तचेताः त्वत्पादाब्जे पतित्वां मुहुरभि भगवन् अस्तवीद्यच्युतं त्वाम् सर्पं तो ये निमग्नं परमसुकुटिलं कालियं वीक्ष्य शौरे नृत्यन् नृत्यन् फणे त्वं तदनुगदमदं चाकरोस्तं गदं च भूयस्त्वद्वेणुगानाद् अजिदजगदलं मोहितं सर्वमासीत् योषिच्चित्तापहारे निपुणमिदमिति श्रीश किं वर्णनीयम् धृत्वा गोवर्धनं त्वं गिरिमलमदनोः वासवं वीतगर्वं योषिद्भिस्त्वं सलीलं रजनिषु कृतवान् रासकेलिं मनोज्ञां भक्ताग्र्यं गान्धिनेयं तव खलु निकटे प्रेषयामास कंसः हत्वेन्द्रं च मल्लान् यदुवरसबलो मातुलं चावदीस्त्वम् गत्वा सान्दीपनित्वं कतिपयदिवसैः ज्ञानवान् सर्वविद्याः कृत्वा राज्ये नरेन्द्रं विमलतमगुणं चोग्रसेनं जवेन राजानं धर्मसूनुं चरणरदमवन् चैद्यमुख्याद्यिहन्ता रुग्मिण्याद्यष्टयोषां
युदबहुवनिताश्चारमो द्वारकायां विप्रं निःस्वं कुचेलं सदनमुपगतं बाल्यकालैकमित्रं पश्यन् कारुण्यलोलः पृतुगमिह करात् तस्य संगृह्य तूर्णम् लक्ष्मी संवारितोपि स्वयं अपरिमितं वित्तमस्मै ददानः कारुण्याम्बो निधिस्त्वं जय जय भगवन् सर्वलोकादिनाथः यावद्वृद्धि कलेर्वै भवदि बद तदा कल्किरूपोतिहीनान् म्लेच्छान् धर्मैकशत्रून् बरिदपुरुरुषां नाशयिष्यत्यशान्तान् सत्त्वं सत्त्वैकतानां मम मदिम् अनिशं देहि शौरे तदर्थम् त्वत्पादाब्जे पतित्वा मुहुरहमवशः प्रार्थये पद्मनाभ गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायणा अखिलगुरो भगवन् नमस्ते दशकम् 10 सच्चिदानन्दमद्वैतम् पद्मनाभं स्वदैवतं नत्वाभीष्टं प्रार्थयते दशमे दशके नृपः भूषणेषु किल हेमव जगदि मृत्तिकावदवागडे तन्तुजालवदहोपडेष्वपि राजिताद्वयरसात्मकम् सर्वसत्त्वं हृदयैकसाक्षिणम् इहातिमाय निजवैभवं भावयामि हृदये भवन्तम् इह पद्मनाभ परिपाहि माम् चिन्मयाम्बुनिधिवीचिरूप सनकादिचिन्त्य विमलाकृते जातिकर्मगुणभेदहीन सकलादिमूलजगतां गुरो ब्रह्मशङ्करमुगैरमेय विपुलानुभावकरुणानिदे भावयामि हृदये भवन्तम् इह पद्मनाभ परिपाहि माम् मायायावृदतनुबर्हि सृजसि लोकजालम् अखिलं भवान् स्वप्नसन्निभमिदं पुनः सबदि संहर निजबलादहो हन्त कूर्म इव पादम् आत्मनि तु धारयन्त्यदयदा तदा दारुणे तमसि विस्तृते वितिमिरोलसत्यनिशमात्मना देवदेवतनुवाग्मनोभिर्इह यत्करोमि सततं हरे त्वय्यसावहम् अर्पयाम्यखिलम् एतदीश परितुष्यताम् त्वत्पदैकमधिरत्यजोऽपि खलु लोकमीश पुनात्यहो नो रमेश विमुखाशयो भवदि विप्रजातिरपि केवलम् पापयेश किल गूहितुं निजदुश्चरित्रम् इह सर्वदा कृष्णराममधुसूदनेति अनिशमालपत्यहह निष्फलम् एवमीश तव सेवकोऽपि भवदि निन्दितः कलजनैकलौ तादृशं त्वनगमाकृदा वरदमाम् असीमतम् अवैभवम् कस्तु लोग इह निर्भयो भवदि तावकं किल विनापदम् सत्यलोगवसति स्थितोऽपि बदनस्थिरो वसति पद्मभूः एवमीश सदि काकदा
परम पापिनां तु निरयात्मनां तन्मदीय भवबन्धमोहं अयि खण्डयानग नमोऽस्तुते भावयन्ति हि परे भवन्तम् अयि चारुबद्ध विमलासनाः नासिकाग्रधृतलोचना परमपूरकादिजिदमारुताः उद्गदाग्रमदचित्तपद्मम् अयि भावयन्त इह सादरम् भानुसोमशिखिमण्डलोपरि तु नीलनीरदसमप्रभम् श्लक्ष्णनीलकुटिलालकं मकरकुण्डलद्युतिविराजितं मन्दहासकृतसर्वलोक विपुलादिभारम् अतिमोहनं कौस्तुभेन वनमालयापि च विराजितं मदनसुन्दरं काञ्चनाभवसनं भवन्तम् अयि भावयन्ति हृदकल्मषाः ज्ञानमीशबदकर्म भक्तिरपि तत्रयं भवदापकम् ज्ञानयोगविषयेऽधिकार इह वै विरक्तजनताहितः कर्मणीह भवे नृणाम् अधिगसक्तमानसजुषां हरे ये तु नाधिगविरक्त सक्तहृदया हि भक्तिरयितद्धिता देववैभवमजानताद्य तव यन्मया निगदितं हरे क्षम्यतां खलु समस्तमेतद् इह मोदमीश कुरु तावके दीर्घमायुरयि देहसौख्यम् अपि वर्धतां भवत् अनुग्रहाद् पङ्गजाभनयनापदो दलय पद्मनाभ विजयी भव गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायणा अखिल गुरो भगवन् नमस्ते कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृते स्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि गोपिका जीवनस्मरणं गोविन्दा गोविन्दा नारायणा अखिल गुरो भगवन् नमस्ते।